अथ 63 सर्गः। ततो मूर्ध्ना निपतितम् वानरम् वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः। उत्तिष्ठोत्तिष्ठ कस्मात् त्वम् पादयोः पतितो मम अभयम् ते प्रदास्यामि सत्यमेवाभिधीयताम्। किम् सम्भ्रमाद्धितम् कृत्स्नम् ब्रूहि यद्वक्तुमर्हसि। कच्चिन्मधुवने स्वस्ति श्रोतुमिच्छामि वानर। स समाश्वासितस्तेन सुग्रीवेण महात्मना। उत्थाय स महाप्राज्ञो वाक्यम् दधिमुखो ब्रवीत्। नैवर्क्षरजसा राजन्न त्वया न च वालिना। वनम् निसृष्टपूर्वम् ते नाशितम् तत्तु वानरैः। न्यवारयमहम् सर्वान् सहैभिर्वनचारिभिः। अचिन्तयित्वा माम् हृष्टा भक्षयन्ति पिबन्ति च। येभिः प्रदर्शनायाम् च वारितम् वनपालकैः। मामप्यचिन्तयन् देव भक्षयन्ति वनौकसः। शिष्टमत्रापविध्यन्ति भक्षयन्ति तथा परे। निवार्यमाणास्ते सर्वे भ्रुकुटिम् दर्शयन्ति हि। इमे हि संरब्धतरास्तदा तैः सम्प्रदर्शिताः। निवार्यन्ते वनात् तस्मात् क्रुद्धैर्वानरपुङ्गवैः। ततस्तैर्बहुभिर्वीरैर्वानरैर्वानरर्षभाः संरक्तनयनैः क्रोधाद्धरयः सम्प्रदर्शिताः। पाणिभिर्निहताः केचिज्जानुभिराहताः। प्रकृष्टाश्च तदा कामम् देवमार्गम् च दर्शिताः। एवमेते हताः शूरास्त्वयि तिष्ठति भर्तरि। कृत्स्नम् मधुवनम् चैव प्रकामन्तैश्च भक्ष्यते। एवम् विज्ञाप्यमानन्तम् सुग्रीवम् वानरर्षभम् अपृच्छन्तम् महाप्राज्ञो लक्ष्मणः परवीरः। किमयम् वानरो राजन् वनपः प्रत्युपस्थितः। किम् चार्थमभिनिर्दिश्य दुःखितो वाक्यमब्रवीत्। एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना। लक्ष्मणम् प्रत्युवाचेदम् वाक्यम् वाक्यविशारदः। आर्यलक्ष्मणसम्प्राह वीरो दधिमुखः कपिः। अङ्गदप्रमुखैर्वीरैर्भक्षितम् मधुवानरैः। नैषामकृतकार्याणामीदृशः स्याद्यतिक्रमः। वनम् यदभिपन्नास्ते साधितम् कर्म तद्ध्रुवम्। वारयन्तो भृशम् प्राप्ताः पालाजानुभिराहताः। तथा न गणितश्चायम् कपिर्दधिमुखो बली। पतिर्मम वनस्यायमस्माभिः स्थापितः स्वयम्। दृष्टा देवी न सन्देहो न चान्येन हनूमता। न ह्यन्यः साधने हेतुः कर्मणोऽस्य हनूमतः। कार्यसिद्धिर्हनुमतिमतिश्च हरिपुङ्गवे। व्यवसायश्च वीर्यम् च श्रुतम् चापि प्रतिष्ठितम्। जाम्बवान् यत्र नेता स्यादङ्गदश्च महाबलः। हनूमांश्चाप्यधिष्ठाता न तत्र गतिरन्यथा। अङ्गदप्रमुखैर्वीरैर्हतम् मधुवनम् किल। विचित्य दक्षिणामाशामागतैर्हरिपुङ्गवैः। आगतैश्चाप्रधृष्यम् तद्धतम् मधुवनम् हितैः। धर्षितम् च वनम् कृत्स्नमुपयुक्तम् तु वानरैः। पातिता वनपालास्ते तदा जानुभिराहताः। एतदर्थमयम् प्राप्तो वक्तुम् मधुरवागिह। नाम्ना दधिमुखो नाम हरिः प्रख्यातविक्रमः। दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः। अभिगम्य यथा सर्वे पिबन्ति मधुवानराः। न चाप्यदृष्ट्वा वैदेहीम् विश्रुताः पुरुषर्षभा। वनम् दत्तवरम् दिव्यम् दर्शयेयुर्वनौकसः। ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः। श्रुत्वा कर्णसुखाम् वाणीम् सुग्रीववदनाच्युताम्। प्राहृष्यत भृशम् रामो लक्ष्मणश्च महायशाः। श्रुत्वा दधिमुखस्यैवम् सुग्रीवस्तु प्रहृष्य च। वनपालम् पुनर्वाक्यम् सुग्रीवः प्रत्यभाषत। प्रीतोऽस्मि सोऽहम् यद्भुक्तम् वनम् तैः कृतकर्मभिः। धर्षितम् मर्षणीयम् च चेष्टितम् कृतकर्मणा। गच्छ शीघ्रम् मधुवनम् संरक्षस्व त्वमेव हि।
शीघ्रम् प्रेषय सर्वांस्तान् हनूमत्प्रमुखान् कपीन् इच्छामि शीघ्रम् हनुमत्प्रधानान् शाखामृगांस्तान् मृगराजदर्पान् प्रष्टुम् कृतार्थान् सह राघवाभ्याम् श्रोतुम् च सीताधिगमे प्रयत्नम् प्रीतिस्फीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणाम् च राजा अङ्गैः प्रहृष्टैः कार्यसिद्धिम् विदित्वा बाह्वोरासन्नामतिमात्रम् ननन्द इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 63तमः सर्गः।